कविम् पुराणमनुशासितारम् अणोरणीयां समनुस्मरेद्यः सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णम् तमसः परस्तात् कविम् पुराणम् अनुशासितारम् अणोः अणीयांसम् अनुस्मरेत् यः सर्वस्य धातारम् अचिन्त्यरूपम् आदित्यवर्णम् तमसः कविं पुराणमनुषासितारम् अणोरणीयां समनुस्मरेद्यः अणोरणीयां समनुस्मरेद्यः सर्वस्य धातारमचिन्त्यरूपम् सर्वस्य धातारमचिन्त्यरूप आरित्य वर्णन्तमसः परस्तात् आरित्य वर्णन्तमसः परस्तात् कविं पुराणमनुशासिता रमणोरणीयां समनुस्मरेत्यः कविं पुराणमनुशासिता स्य धाता रमचिन्त्यरूपमादित्य वर्णन्तमसः परस्तात् सर्वस्य धाता रमचिन्त्य परस्तात् कविं पुराणमनुशासिता रमणोरणीयां समनुस्मरेद्यः कविं पुराण रमणो सर्वस्य धातारमचिन्त्यरूपमादित्यवर्णन्तमसः परस्तात् सर्वस्य धातारमचिन्त्यरूपमादित्यवर्णन्तमसः परस्तात् कविं पुराणमनुशासितारमणोरणीयां समनुस्मरेत्यः सर्वस्य धातारमचिन्त्यरूपमादित्यवर्णन्तमसः परस्तात् कविं पुराणमनुशासितारमणोरणीयां स मनुस्मरेद्यः सर्वस्य धातारमचिन्त्यरूपमादित्यवर्णन्तमसः परस्तात्